श्रीविष्णुस्तोत्रम्। नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति। एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम्। सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम्। यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति। दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रहा विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते। येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः। इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ। सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम्। पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत्। शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा। ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति। विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति। एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः
कुपथं तं विजानीयात् गोविन्दरहितागमम् सर्ववेदेषु यत् पुण्यम् सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम् यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रह विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थ सन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत् शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम् सर्ववेदेषु यत् पुण्यम् सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम् यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रह विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते
येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत् शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम् सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम् यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रह विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत् शिवालये पठे नित्यं
तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम् सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम् यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रह विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः इह लोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत् शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च
जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति। एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम्। सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम्। यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति। दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रह विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते। येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः। इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ। सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थ सन्निधौ पार्थ ध्यात्वा मनसि केशवम्। पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत्। शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा। ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति। विलयं यान्ति पापानि चान्यपापस्य का कथा। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति। एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम्। सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम्। यो नरः पठते नित्यं
त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रह विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थ सन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत् शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम् सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम् यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रह विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ
सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत् शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम् सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम् यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रह विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत् शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो
विष्णुलोकं स गच्छति। नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति। एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कुपथं तं विजानीयात् गोविन्दरहितागमम्। सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम्। यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति। दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रह विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते। येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः। इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ। सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधो पार्थ ध्यात्वा मनसि केशवम्। पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत्। शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा। ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति। विलयं यान्ति पापानि चान्यपापस्य का कथा। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। नमः कमलनाभाय नमस्ते जलसायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवं प्रति गच्छति। एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः
कुपथं तं विजानीयात् गोविन्दरहितागमम् सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं संवाप्नोति स्तुत्वा देवं जनार्दनम् यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति दह्यन्ते रिपुवस्तस्य सौम्याः सर्वे सदाग्रहा विलीयन्ते च पापानि तवे यस्मिन् प्रकीर्तिते येनेध्यातः श्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः इह लोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधीते द्वादशम्यां मम सन्निधौ सनिर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभेत् शिवालये पठे नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति श्रीविष्णुस्तोत्रम् श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः।